जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः। अष्टमः श्लोकः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोष अनुदर्शनम्। ओम। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् क्षेत्रक्षेत्रज्ञविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, आत्मसाक्षात्कारं प्राप्तुं ये गुणाः आवश्यकाः भवन्ति अहं त्वाम् इदानीं शिक्षयन् अस्मि। अहं त्वां 9 गुणान् उपदिष्टवान्। इदानीं 10मो गुणः भवति लौकिकभोगात् स्व आकाङ्क्षानाम् उत इच्छानाम् अपाकरणम्। लौकिकभोगानां प्राप्तिः दुर्लभं तथा पीडाकारकं भवति। तेषां भोगानां संरक्षणं दुर्लभं भवति। लौकिकभोगानां नाशः अपि दुःखकारकः भवति, येन स्वास्थ्यनष्टं भवति। अतः लौकिकभोगेषु सम्बन्धितपीडान् चिन्तयन्तः लौकिकभोग आसक्ताः न भवितव्याः इति निश्चयं कर्तव्यम्। 11 गुणः अनहङ्कारः। आत्मा शरीरात् विशिष्टः इति जानन् मदीयः इत्यस्य भावना त्यक्तव्या। 12 गुणः जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनं भवति। एवं श्रीकृष्ण परमात्मा अस्माभिः परिगृहीतव्यान् गुणान् वर्णयति। श्रीकृष्ण परमात्मनः उपदेशान् ध्यायन्तः वयं सर्वे श्रीकृष्ण परमात्मना वर्णितान् गुणान् वर्धयितुं प्रयत्नं कुर्मः। अस्माकं जीवनं सार्थकं कर्तुं श्रीमन्नारायणे शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्ण परमात्मनः वचनानि अनुसरामः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। श्रीमद्भगवद्गीतायाः सारांशः 8 प्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः।
भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोष अनुदर्शनम्। ओम। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्।